क्षम्यतां किञ्चित् समस्या जाता तावदेव। अस्तु, सर्वेषां सादरं नमस्कारः। अस्मिन् वैश्विकसङ्कटसमये अपि कार्यविषये चिन्तनं कुर्वन्तः ध्येयवादिनः एतस्य अपि समयस्य सदुपयोगं कर्तुं योजनां कुर्वन्ति। तस्य गृहे एव भवितव्यं, गृहे एव भूत्वा सर्वाणि कार्याणि करणीयानि। तादृशे समये गृहे उपविश्य एव यद् कार्यं स्वीकृतं, यः ध्येयः अस्माभिः स्वीकृतः, तस्य ध्येयस्य आधारेण जीवनं कर्तुं, कार्याणि कर्तुं चिन्तयन्ति इति ध्येयवादिनां कार्यकर्तॄणां स्वभावः। अतः एव संस्कृतभारत्याः कार्यकर्तारः एवं विभिन्ननवमाध्यमानां द्वारा सरस्वत्याः आराधनां, संस्कृतमातुः सेवां कुर्वन्ति। अतः प्रथमं आन्ध्रप्रदेशस्य कार्यकर्तारः ये एतादृशव्याख्यानमालायाः आयोजनं कृतवन्तः, ते सर्वेपि अभिनन्दनीयाः। अद्य अस्माकं चर्चायाः विषयः अस्ति भारतीयजीवनदर्शनम् इति। भारतीयजीवनदर्शनं किम् इति चिन्तयामः। तत्र स्वाभाविकरूपेण सर्वेषामपि अन्तरङ्गे समानविचारः आगच्छति। एषः तु सनातनधर्मः अस्ति, सनातनजीवनदर्शनमस्ति इत्यादिकं। भारतीयजीवनदर्शनम् इति शब्दं स्वीकृत्य तस्य किञ्चित् विश्लेषणं कर्तुम् अस्य समयस्य सदुपयोगं करोमि इति अहं चिन्तितवान्। यथा भारतीयजीवनदर्शनं, तत्र भारतीय इति एकं पदमस्ति, जीवनदर्शनम् इति अपरं पदमस्ति। अथवा जीवनम् इति स्वीकुर्मः, दर्शनम् इति स्वीकुर्मः, तर्हि पदत्रयमस्ति। तत्र दर्शनं वयं तु जानीमः, न्यायदर्शनं, मीमांसादर्शनम् इत्यादि इत्यादि दर्शनानि सन्ति अस्माकं प्रमुखानि षड् दर्शनानि। आस्तिकदर्शनानि, नास्तिकदर्शनानि इति विभागः अस्ति। अतः दर्शनम् इति शब्दः अस्माकं परिचितः। दर्शनं तु वयं पश्यामः एव, अनुभवः अस्ति। अनुभवात् उपरि अथवा अनुभवस्य परमकाष्ठा इति रीत्या स्यात् दर्शनम् इति शब्दस्य स्वीकरणं। कारणम् अनुभवः तस्य परमकोट्यां साक्षात् दृश्यते एव। अतः दर्शनमिति पदम् अस्माभिः स्वीकृतं स्यात्। संस्कृतक्षेत्रे सुपरिचितः
शब्दः। तर्हि कस्य दर्शनमस्ति? जीवनदर्शनमस्ति, जीवनस्य दर्शनमस्ति। यदि तत्र जीवनदर्शनमिति शब्दस्य चिन्तनं वयं कुर्मः, तद् जीवनस्य दर्शनं भवितुमर्हति, जीवनेनापि दर्शनं भवितुमर्हति, जीवनं दर्शनमपि भवितुमर्हति। तथैव जीवनाय दर्शनमपि भवति, जीवने दर्शनमपि भवितुमर्हति। एवं जीवनदर्शनस्य विश्लेषणं किञ्चित् वयं कर्तुं शक्नुमः। तर्हि भारतीयम् इति विषयः अनन्तरं स्वीक्रियते। आरम्भे जीवनदर्शनमित्येव वयं चिन्तयामः। जीवनदर्शने जीवनस्य दर्शनम् इति एकं प्रथमं वयं चिन्तनं कुर्मः। तर्हि यद् जीवनं प्रचलति, सर्वेषामपि जन्म आरब्धं पुनः मरणं यदा भवति, मरणपर्यन्तं यः कालः अस्ति, तस्य कालस्य उपयोगः कथं क्रियते, तद् जीवनम् इति सामान्यतया वयं स्वीकर्तुं शक्नुमः। तर्हि तस्मिन् कालघट्टे कालावधौ वयं किं पश्यामः, वयं कथं पश्यामः, तस्य आधारेण जीवनदर्शनम् अस्माकं पुरतः भवति। तर्हि यद् जीवनमस्ति, जन्मतः मरणपर्यन्तं यः कालः अस्ति, तस्मिन् काले वयं कथं जीवामः, कस्य आधारेण जीवामः, कया दृष्ट्या जीवामः, केन उद्देशेन जीवामः, एतत् सर्वमपि तत्र मिश्रितम् अस्ति एव। तथा तस्य जीवनस्य दर्शनं कथं, तदेव जीवनदर्शनम्। इदानीम् अहमस्मि, वयं स्मः मनुष्याः, तथैव अस्मान् अतिरिच्य अस्मिन् प्रपञ्चे बहूनि वस्तूनि, बहवः जीवजालाः सन्ति, लघु लघु अणवः। इदानीं सर्वान् अपि अत्यन्तं भाययति कोरोना, अत्यन्तं सूक्ष्मजीवी, परन्तु समग्रविश्वमपि कम्पयति। तादृशसामर्थ्यं तस्य जीविनः अस्ति। सः कोरोना अणु ततः आरभ्य पक्षिजालाः, वृक्षाः, एवमेव कति जीविनः सन्ति। तत्र स्थावराः सन्ति, जङ्गमाः सन्ति, अण्डजाः सन्ति, उद्भिजाः सन्ति, नानाविध सृष्टि विन्यासः। एतत् सर्वं मिलित्वा प्रपञ्चः अस्ति। तस्मिन् प्रपञ्चे अहं जीवामि। तथा जीवनसमये एषः प्रपञ्चः कथम् अहम् एतं प्रपञ्चं पश्यामि, कथम् अस्य प्रपञ्चस्य दर्शनम् अहं करोमि, तस्य आधारेण मम जीवनस्य स्वरूपं परिवर्तते।
इत्युक्ते अहं कः अस्मि, एषः प्रपञ्चः कः, कीदृशः, मम च अस्य प्रपञ्चस्य च कः सम्बन्धः। एवं प्रकारेण यत् चिन्तनम् अस्ति तत् चिन्तनं सर्वं मिलित्वा जीवनदर्शनम् इति स्वीकर्तुं वयं शक्नुमः सामान्यरीत्या। तथा एतस्मिन् जीवने अहं कः, एषः प्रपञ्चः कः, तयोर्मध्ये कः सम्बन्धः। यदा एतस्मिन् विषये सम्यक् चिन्तनं भवति, एका दृष्टिः लभते, तत् तस्य जीवनदर्शनं। तत्र अस्माकं देशे प्रसिद्धः विचारः, प्रसिद्धं चिन्तनम् एतदस्ति, वयं मनुष्याः एकाकिनः न, एतेन प्रपञ्चेन सह अस्माकं ताळमेलः अस्ति। अस्माकमपि जीवनम् एतेन प्रपञ्चेन सह अस्ति। वयं प्रपञ्चस्य एक अंशः। तथा मम च एतस्याः प्रकृतेः, एतस्य प्रपञ्चस्य च सम्बन्धः अस्ति। ये अनया दृष्ट्या यदा अहं चिन्तयामि तदा मम प्रत्येकं कर्म अपि, प्रत्येकं कार्यमपि एतस्य प्रपञ्चस्य चिन्तनेन सह सन्तुलितं भवेत्। मम बन्धुः अस्ति, कदापि अहम् एतस्य प्रपञ्चस्य हानिकारकम् अथवा क्लेशजनकं कार्यं न करोमि, मया कर्तुं न शक्यते। कारणं किम्? एतत् मम अस्ति। तद् चिन्तनम् अत्र एतस्मिन् देशे विद्यमानाः ऋषयः, पूर्वजाः अस्माकं, ते अनुभूतवन्तः। ते तस्य जीवनस्य एका मार्गदर्शिकां निर्मितवन्तः। तस्य आधारेण परम्परया अत्र एकं जीवनं प्रचलति। तेन कारणेन वयम् एतस्य दर्शनस्य भारतीयजीवनदर्शनम् इति वदामः। वस्तुतः एतत् जीवनदर्शनं सनातनमस्ति। यथा वयं प्रपञ्चस्य विषये चिन्तनं कर्तुम् आरम्भं कृतवन्तः, तथा एतस्मिन् प्रपञ्चे किं किं प्रचलति? नक्षत्राणि सन्ति, ग्रहाः सन्ति, उपग्रहाः सन्ति। एतत् सर्वं निरन्तरं चलति। सूर्यः प्रातःकाले उदयं करोति, सायम् अस्तं गच्छति। चन्द्रः अपि, पौर्णमी अस्ति, अमावास्या अस्ति, एतत् सर्वमपि अस्ति। कालाः, ऋतवः, एतादृश यानि परिवर्तनानि सन्ति, सर्वमपि एकक्रमबद्धमस्ति। एवमेव न चलति। सूर्यः प्रतिदिनं प्रातःकाले पूर्वस्यां दिशि एव उदयं करोति। सूर्योदयः प्रातःकाले अस्ति एव। तस्य विज्ञानस्य सूर्यः स्थिरः अस्थिरः सः विषयः तु भिन्नः, तद् न वदामि। प्रायोगिकजीवने वयं यद् अनुभवामः तस्य आधारेण वदन्नस्मि। अन्यत् विज्ञानं तद् तत्र तिष्ठतु। इदानीं तद्विषये वयम् अग्रे किञ्चित् पश्यामः। अतः एतत् सर्वं कथं प्रचलति? काले वर्षतु पर्जन्यः, पृथिवी सस्यशालिनी। एतत् सर्वमपि काले वृष्टिः भवति, तदा एव काले कृषिः भवति, ततः
वस्तूनां धान्यादीनां वृद्धिः भवति, सर्वेषामपि जीवनं सुखमयं भवति। एतत् सर्वं चलति, न मम नियन्त्रणे अस्ति, न मम इत्युक्ते मनुष्येण निर्मितनियमस्य आधारेण एतत् चलति। एतत् सर्वं प्रकृतेः नियमः। अतः अत्र लघुपिपीलिका अपि ततोपि लघुतमः एक अणु अपि परमाणुतुल्यजीवी अपि जीवति। तिमिङ्गलगिलोप्यस्ति इति श्रुतमस्ति। महामहा जीविनः अपि सन्ति, किन्तु सर्वेषामपि जीवनस्य काचित् व्यवस्था अत्र अस्ति। सर्वे अपि तेषां स्तरे तेषां स्थाने सुखेन जीवितुं शक्नुवन्ति। तथा एका व्यवस्था अत्र दृश्यते। एषा व्यवस्था केन निर्मिता इति चिन्त्यते तर्हि तत्र तस्य कारणम् इति रूपेण ईश्वरः इति केचन चिन्तयन्ति। ते ईश्वरस्य सृष्टिः एषा इति विचिन्त्य तथा भक्त्या जीवनं कुर्वन्ति, आराधनां कुर्वन्ति। ये ईश्वरं न चिन्तयन्ति, चिन्ता नास्ति, परन्तु ते अपि एतस्याः व्यवस्थायाः विषये श्रद्धालवः सन्ति। अतः एषा नियमः एव परममुख्यः। सः एव धर्मः। सर्वस्यापि स्थितिः यथा अस्ति तथा एका रचना, दिव्या रचना, अलौकिकी रचना, अद्भुता रचना, सा रचना धर्मः। अतः अस्माकं जीवनस्य दर्शनं किमस्ति इत्युक्ते एवं प्रपञ्चे सर्वमपि एकस्यां व्यवस्थायाम् अस्ति। अहमपि तत्र अन्तर्भूतः अस्मि। मया तस्याः व्यवस्थायाः अनुगुणं जीवनं करणीयं। तस्याः व्यवस्थायाः हानिः मया न करणीया। एषा दृष्टिः सनातनदृष्टिः, धार्मिकी दृष्टिः। एतादृशधर्मस्य आधारेण जीवनं भारतीयजीवनदर्शनम्। तर्हि एवं चिन्तनस्य कारणं किम्? एतदेव कारणं। प्रपञ्चे विद्यमाननियमाः सर्वेषामपि स्थानं, कस्यापि स्थानं नास्ति इति नास्ति। लघुतमस्यापि अत्यन्तं बृहत्तमस्यापि सर्वेषामपि स्वस्य एकं स्थानम् अस्ति। सर्वेषामपि चिन्तनमस्ति, सर्वेषामपि भोजनजीवनव्यवस्था अत्र अस्ति। अतः तां व्यवस्थां ज्ञात्वा तदनुगुणजीवनमेव जीवनदर्शनं, सनातनजीवनदर्शनं, धार्मिकं जीवनम्। एतत् जीवनम्, एतादृशी चिन्ता, एतादृशं चिन्तनम्, एतादृशः विचारः अस्मिन् देशे दीर्घकालतः प्रचलति, अद्यापि प्रचलति। एषः देशः भारतम् इति विख्यातः इति कारणेन वयम् एतस्य दर्शनस्य भारतीयजीवनदर्शनम् इति वदामः। वस्तुतया एतत् मानवीयजीवनदर्शनमस्ति, सनातनजीवनदर्शनमस्ति, हैन्दवजीवनदर्शनमस्ति। एतानि सर्वाणि पदानि वस्तुतया परस्परपूरकाणि, पर्यायपदानि। वस्तुतया सनातनजीवनदर्शनम् इति एतस्य कथनं योग्यमिति अहं चिन्तयामि। तर्हि एतस्मिन् जीवनदर्शने
कथमस्ति एतस्य सम्बन्धस्य आधारेण अहं कः इति अवगमनम् अन्वेषणं यदा तद् अन्वेषणं निरन्तरं चलति एकस्मिन् समये तद्वयम् अवगच्छामः अहं ब्रह्म अस्मि अथवा अहम् एतस्य समग्रप्रपञ्चस्य एकः भागः अस्मि। एवं यदा अवगमनं भवति अनन्तरं तस्य आधारेण एकः जीवनक्रमः भवति। सः जीवनक्रमः एवमस्ति, या व्यवस्था यः धर्मः तस्य धर्मस्य पोषकरूपेण मया जीवनं करणीयम्। तदेव आत्मनो मोक्षार्थं जगद्धिताय च। आत्मनो मोक्षार्थम् इत्युक्ते ज्ञानं मनुष्यः ज्ञानं प्राप्तुं जीवनं करोति। मनुष्यजीवनस्य लक्ष्यं तदस्ति। इदानीं वयम् एकवारं बहिः सर्वत्र पश्यामः तर्हि किं पश्यामः? एकत्र दुःखानि दुरितानि इत्यादिकं सन्ति। तत्र स्वार्थतायाः कारणेन असूयाः कारणेन एतादृश दुर्गुणानां दुर्वासनानां कारणेन एव एते क्लेशाः। परन्तु यत्र आनन्दस्य अनुभूतिः अस्ति तत्र शुद्धान्तःकरणे एव। यस्य अंधःकरणे हृदये दुर्वासनाः न सन्ति तस्य शुद्धम् अंतःकरणं शुद्धं मनः तत्र सत्यस्य प्रकाशनं भवति। तदा सदा अवगच्छति एषः प्रपञ्चः कः, तस्य मम च बन्धः कः इत्यादिकं स्वयम् अवगच्छति निष्कळङ्कहृदये। तदनन्तरं तस्य आधारेण जीवनम्। अतः प्रथममस्ति आत्मनो मोक्षार्थं। मोक्षः इत्युक्ते एतत्। एतादृशरूपेण यद् ज्ञानप्राप्तिः अस्ति सः मोक्षः इति सामान्यतया वयं स्वीकर्तुं शक्नुमः। यदा तद् ज्ञानं लभते तदा पुनः तत्र भयं नास्ति। कारणम् अहम् एकाकी नास्मि, अहम् एतस्य प्रपञ्चस्य एक अङ्गभूतः। सः विचारः यदा भवति अहम् एतस्मात् भिन्नः नास्मि इति विचारः भवति, तथा भेदः यत्र नास्ति तत्र कुत्र भयम्? एकत्वमनुपश्यतेः तत्र को मोहः? एकत्रमनुपश्यतेः इति श्रुतिः वदति। कशोकः को मोहः एकत्रमनुपश्यतेः। दुःखमपि नास्ति, अन्य आग्रहोऽपि नास्ति, सर्वम् अत्रैव अस्ति, सर्वमस्ति। दुःखमपि नास्ति, आग्रहः नास्ति, भयं नास्ति, भीतिः नास्ति। अतः आत्मनः मोक्षः इत्युक्ते एतस्याः अवस्थायाः प्राप्तिः। तद् कथं प्राप्तुं शक्यते? तदर्थं ये मार्गाः सन्ति वेदादिषु ग्रन्थेषु उल्लिखितमस्ति। अथवा संग्रहरूपेण चिन्तयामः चेत् भगवद्गीता। गीतायाम् एतत् सर्वमपि सर्वोपनिषदो गावो दोग्धा गोपालनन्दना इत्यादिकं यदस्ति सर्वमूलभूतविचाराणां सङ्ग्रहः अस्ति। कथं जीवनीयं, कथम् अस्माभिः चिन्तनीयम्, एतत् सर्वं भगवद्गीतायां सङ्ग्रहरूपेण दत्तमस्ति। तस्यैव विस्तृतव्याख्यानम् अथवा कैन्वास् इति वयं वक्तुं शक्नुमः। वेदाः, उपनिषदः, एतत् सर्वमपि वेदवाङ्मयं पूर्णमपि सङ्ग्रहेण वयं ज्ञातुं शक्नुमः एतत् किम् अस्ति इति। तत्र आत्मनः मोक्षार्थम् इति। अतः स्वस्य ज्ञानार्थं जीवनं। तद् किमर्थं वयं पूर्वं चिन्तितवन्तः? यथा
मनुष्यजीवनस्य उद्देश्यं लक्ष्यं केवलं भोजनं निद्रा न, ज्ञानप्राप्तिः। ज्ञानम् इत्युक्ते किम्? एतदेव ज्ञानम्। अहं कः, एषः प्रपञ्चः कः, अस्माकं कः बन्धः अस्ति, एतस्य ज्ञानम् एव ज्ञानम्। तत्र द्वयमपि अस्ति। प्रपञ्चविषये ज्ञानम् इत्युक्ते भौतिकज्ञानं, परा अपरा इत्यादिकमपि वदति। आत्मीयज्ञानं, स्वस्य विषये ज्ञानं, तदाध्यात्मिकज्ञानं, द्वयमपि आवश्यकं। तदर्थं कथं तद् प्राप्तुं शक्यते इति भगवद्गीता इत्यादि ग्रन्थेषु अस्माकं पूर्वजाः तेषां जीवनस्य अनुभवस्य आधारेण विवरणं कृतमस्ति। अतः जीवनदर्शनस्य प्राप्तिनिमित्तं ये अनुभविनः उक्तवन्तः तेन मार्गेण गन्तव्यं। जीवनदर्शनं यदा लभ्यते अनन्तरं तदनुगुणम् एव जीवनं करणीयं। तदा किम्? एषः प्रपञ्चः, अहं च सम्बन्धिनः, एषः धर्मः, तस्य रक्षणं कृत्वा तस्य पोषकरूपेण मया जीवनं करणीयम्। ये ईश्वरः इति अन्यं पदमपि, अन्य एक मूलकारणमपि चिन्तयति, ते चिन्तयन्ति एतत् सर्वमपि ईश्वरस्य लीला, अहम् ईश्वरसृष्टेः आराधनां करोमि, सेवां करोमि, भजनं करोमि। ईश्वरस्य भजनं करोमि इत्युक्ते भज सेवायाम् इति, सेवनं करोमि इत्येव अर्थः। तर्हि भारतीयजीवनदर्शनं किं पाठयति इत्युक्ते अहम् अत्र विद्यमाने सर्वजीवजालाः च बान्धवाः, मया एते सर्वे मदीयाः इति विचारेण सर्वेषां सेवा करणीया, पूजा करणीया। एतदेव भारतीयजीवनदर्शनम्। एतद् जीवनदर्शनं वयं भारतस्य सर्वरङ्गेषु अपि द्रष्टुं शक्नुमः। यदा वयम् अस्यां व्याख्यानमालायां विभिन्नानां शास्त्राणां काव्यानां सर्वं चर्चां कृतवन्तः, तत्र सर्वत्र वयम् एतमेव अंशं द्रष्टुं शक्नुमः, न अन्यत् किमपि। अस्य आधारेण वेदाः वदन्ति अथवा वेदः वदति, वेदः इत्युक्ते ज्ञानमेव। किं वदति? सत्यं वद, धर्मं चर, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव। समाप्तम्। अस्मिन् लोके कथं जीवनीयं? ऋषयः वदन्ति सत्यं वक्तव्यं, यत्किमपि वदति तद् सत्यमेव भवेत्। करणीयं किं करणीयं? धर्मः चरणीयः। धर्मः कः? पूर्वं वयं चिन्तितवन्तः, अस्य प्रपञ्चस्य व्यवस्था या अस्ति तस्य पोषकरूपेण यद् वयं कुर्मः सः धर्मः। अतः धर्मं चर। तथा अत्र विद्यमानाः सर्वे सन्ति, ते के? तत्र सर्वेपि देवाः। यथा मयि चैतन्यमस्ति तथैव सर्वत्र चैतन्यमस्ति। प्रथममहं कस्य परिचयं प्राप्तवान्? मातुः। अतः प्रथमपाठः स एव मातृदेवो भव। भवान् चिन्तयतु, भवतः प्रत्यक्षदेवता अस्ति माता, पुनः पिता, आचार्यः, अतिथिः। अतिथिः इत्युक्ते एकया दृष्ट्या
अन्ये सर्वेपि अन्तर्भूताः। केवलम् अतिथिरूपेण ये गृहम् आगच्छन्ति ते केवलं न, अस्माकं जीवने नूतन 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 कति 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 विधानां जनानां जीविनां वस्तूनां परिचयं वयं प्राप्नुमः। ते सर्वेपि अतिथयः। सर्वत्रापि चैतन्यमेव विलसति इति पाठः। एवं ऋषिः उक्तवान् वेदे। तत्त्वम् अभवत्। तस्य तत्त्वस्य आविष्काररूपेण इतिहासानां सृष्टिः अभवत्। रामः धर्मस्य मूर्तिमत् रूपं, सत्यं कथं पालनीयम् इत्यस्य उदाहरणम्। एवं सत्यं वद, धर्मं चर, कथम् इत्युक्ते पश्यतु, रामं पश्यतु तथा, कृष्णं पश्यतु तथा, युधिष्ठिरं पश्यतु तथा। एवम् एकैकस्यापि अस्ति तत्र अधर्मः, धर्मस्य समानरूपेण धर्मस्य महत्त्वं ज्ञापयितुम् अधर्मस्यापि चित्रणम् अस्ति। तथा जीवति चेत् के क्लेशाः, एवं जीवति चेत् के लाभाः, तस्य प्रत्यक्ष उदाहरणानि। अतः कृष्णः रामः सर्वेषां प्रियाः जाताः। कंसः रावणः ते राक्षसाः जाताः। जनानाम् अन्तरङ्गेऽपि तथैव अस्ति। कथं भवितव्यं, कथं जीवनीयम् इत्यस्य उदाहरणानि लभ्यन्ते। अग्रे गच्छामः चेत् यानि दर्शनानि सन्ति, वेदाङ्गाः सन्ति, एते सर्वे अपि अनया दृष्ट्या एव प्रपञ्चस्य विश्लेषणं, स्वस्य विश्लेषणम् एतद्द्वयमपि करोति। न्यायवैशेषिकं भवतु, साङ्ख्ययोगः भवतु, मीमांसा भवतु, उत्तरमीमांसा भवतु, पूर्वमीमांसा भवतु, सर्वत्रापि एतेषाम् एव अंशानां विचिन्तनं प्रचलति, सत्यस्य अन्वेषणं प्रचलति। किं सत्यं? पृथिव्यप् तेजो वायु आकाश काल दिग्मनांसि, एवमेव प्रकारेण एषः प्रपञ्चः कः? तदा अग्रे गत्वा एतत् सर्वमस्ति। साङ्ख्या अभवन्, पुरुषविशेषः आवश्यकः इति ज्ञातम्। अतः पुरुषविशेषस्य ईश्वरः इति सङ्कल्पनं कृतम्। एवम् अग्रे अग्रे गत्वा सर्वं खलु इदं ब्रह्म, अहं ब्रह्मास्मि इति प्राप्तम्। एवं प्रकारेण तस्य चिन्तनस्य क्रमिकविकासः अथवा तस्य किं वदामः, तस्य वर्धनम् एवमेव जातम्। एतदेव अग्रे काव्येषु पश्यामः। कालिदासस्य साहित्यं भवतु, रघुवंशस्य वर्णनं, शैशवे अभ्यस्तविद्यानां यौवने विषयैषिणाम्, एवं प्रकारेण चतुराश्रमाः कथं कथं जीवनीयं, कथं ते जीवनं कृतवन्तः आसन्, तथैव एकराज्यवंशस्य उन्नतिः अधोगतिः, किं करोति चेत् औन्नत्यं भवति, किं करोति चेत् अवनतिः भवति, तस्य वर्णनम्। अतः तत्रापि धर्मः मुख्यः। कः धर्मः, कथं धर्मः आचरणीयः? महाभारतं तत्तु अस्ति। वयम् इतिहासस्य विषये ईषत् चिन्तितवन्तः। एवं रामायण महाभारतयोः आश्रयेण अथवा आधारेण अन्ये सर्वकृतयः, कुमारसम्भवः, कथा एका कुमारसम्भवः अस्ति, परन्तु तत्र अस्ति पार्वती एका, भूलोकसुन्दरी, परन्तु सा तस्याः प्रियतमरूपेण चिन्तयति सर्वसङ्गपरित्यागिनः परमशिवस्य प्राप्तिः। तदर्थं स्वस्य एतद् नश्वरं सौन्दर्यं तद् किमपि नास्ति, आन्तरिकसौन्दर्यं, तस्य मूर्तिमत् रूपं शिवः।
शिवस्य प्राप्तिनिमित्तं तस्याः तपश्चर्या। एवं प्रकारेण जीवनस्य तन्मध्ये अन्याः अंशाः अपि आगच्छन्ति। जीवनस्य तत्त्वानि यानि मूलग्रन्थेषु उक्तानि तस्य सर्वस्यापि प्रत्यक्ष उदाहरणानि। एवं प्रकारेण नाटकेषु काव्येषु सर्वमपि एतस्य दर्शनस्य एव वर्णनं नानाप्रकारेण। काव्यस्यात्मा ध्वनिरिति बुधैः। बुधाः काव्यस्यापि आत्मा अस्ति। तद् किं? ध्वनिः इति। उक्तशब्दे नास्ति, तस्य अनुरणनरूपेण अन्तरङ्गे जायमान रसानुभूतिः। एवं प्रकारेण साहित्यशास्त्रे अपि किमर्थमन्यत् कामशास्त्रमपि रचितवन्तः। यत् यत् भवान् चिन्तयति, परन्तु तद् परिपूर्णमनसा सम्पूर्णसमर्पणेन करणीयं। कारणं किं? भवान् एतस्य समग्रप्रपञ्चस्य एकः भागः अस्ति। तर्हि भवतः भागः कः इति भवान् यदा अवगच्छति तद् भवान् सम्यक् रूपेण करोतु। तदेव भवतः कार्यं, भवतः धर्मः सः। एवं प्रकारेण वर्णयितुमेव एतादृश विभिन्नशास्त्राणि विभिन्नग्रन्थाः जाताः। सर्वत्र अंशः एष एव, धर्मस्य आधारेण जीवनं। मीमांसकाः इति चिन्तयन्ति, तेषाम् अन्यत् किमपि नास्ति, कर्म, वेदोक्तं कर्म यज्ञयागादिकं तस्य आधारेण प्रतिक्षणं प्रतिपदं नियमाः कर्मठः। परन्तु कर्म एव तेषां दृष्ट्या परममुख्यम्। एतस्य प्रपञ्चस्य प्रत्येकक्षणे अपि तादृशश्रद्धया जीवनम्। अद्वैतिनः अपरे एवं सर्वे अपि स्वस्य दर्शनस्य आधारेण, परन्तु दर्शनस्य मुख्यबिन्दुः अस्ति अहं प्रपञ्चः, एतयोः बन्धः, तद् ज्ञानं। तत्र अहं किम् अंशं प्राप्तवान्, कम् अंशं प्राप्तवान्, कीदृशं दर्शनं प्राप्तवान्, तस्य आधारेण तद् मुख्यं विचिन्त्य तत्र परिपूर्णसमर्पणभावेन जीवनचरणं, सः एव धर्मः। एतदेव समग्रसंस्कृतवाङ्मये वयं द्रष्टुं शक्नुमः। एवम् अग्रे गच्छामः चेत् जीवनदर्शनस्य वयं किञ्चित् यद् विश्लेषणं कृतवन्तः, जीवनस्य दर्शनं, तस्मिन् विषये वयम् एतावत् चिन्तनं कृतवन्तः। जीवनस्य दर्शनं, जीवनं किमस्ति, तस्य दर्शनम्। एतदेव अन्यत् जीवनाय दर्शनम् इति स्वीकुर्मः। तर्हि कथं जीवनीयं, तदर्थं किं दर्शनं योग्यं, तया दृष्ट्या अपि एतस्य स्वीकरणं कर्तुं शक्यते। यथा पूर्वं वयं चिन्तितवन्तः आत्मनो मोक्षार्थं जगद्हिताय, तदर्थमेव जीवनं करणीयं। तर्हि तद् कथं जीवनं करणीयं, तदर्थं दर्शनम् एतत् भारतीयदर्शनं। तत्र सङ्ग्रहरूपेण भगवद्गीतायाः विषयः आगतः। कथं जीवनीयं, कथं भवता चिन्तनीयं, तस्य आधारेण कथं भवतः कार्याणि भवेयुः, तथा एकैकस्तरे अपि कथम् इति भवतः रुच्यनुसारं, भवतः वासनायाः आधारेण यत्किमपि भवान् स्वीकर्तुं शक्नोति। परन्तु सर्वत्र
पूर्णमनसा समर्पणबुद्ध्या करणीयं। भवान् यदि ईश्वरं मन्यते तर्हि ईश्वरार्पणबुद्ध्या इति, ईश्वरं न मन्यते तर्हि अपि धार्मिकबुद्ध्या इति। एतस्य प्रपञ्चस्य रचना यः धर्मः अस्ति, यः नियमः अस्ति, महानियमः, तस्य महानियमस्य आधारेण तस्य नियमस्य परिपूर्णसमर्पणं भावनया जीवनं करणीयम्। एवं जीवनाय दर्शनं, जीवनं कथम् अग्रे गच्छेत् तदर्थम् एक मार्गदर्शनमपि एतद् दर्शनं। जीवनम् अग्रे अग्रे नेतव्यं, तदर्थं कथम्? एका वृत्तिः आवश्यकी, अस्तु वैद्यवृत्ति, तर्हि वैद्यवृत्ति कथं करणीया अस्ति? इदं शरीरं धर्मस्य निमित्तमस्ति, अतः शरीरमाद्यं खलु धर्मसाधनं। तर्हि आयुर्वेदे वदति एतद् वैद्यशास्त्रं किमर्थं? धर्मस्य रक्षणार्थमस्ति, धर्मार्थमेव। कवितां स्वीकरोति, तत्रापि धर्मनिमित्तमस्ति, धर्म एव आधारः। तत्रापि कवेः धर्मः इत्यादिकम् अस्ति। ततः आरभ्य किमर्थं काव्यं, काव्यं यशसे अर्थकृते व्यवहारविते इत्यादि रूपेण तत्रापि धर्मः विषयः इति आगच्छति। एवं प्रत्येकरङ्गे अपि कथं जीवनीयम् इत्यस्य दर्शनं, जीवनाय दर्शनं। तथा जीवनं करोति चेत् परमानन्दः लभते। तस्य कारणानि पूर्वमस्माभिः चिन्तितानि। अहम् एकाकी नास्मि, अहम् एतस्य प्रपञ्चस्य अङ्गभूतः अस्मि। द्वितीयमस्ति जीवने दर्शनं। जीवनं यदस्ति अस्माकं जीवनं, तस्मिन् जीवने एकं दर्शनम् आवश्यकं। कथं तद् जीवने दर्शनं? ये अस्माकं राष्ट्रनेतारः, समाजसेवकाः, तेषां जीवनं जीवने दर्शनम् इति वयं स्वीकुर्मः। स्वामी विवेकानन्दः जन्मना सा तथा नासीत्, परन्तु रामकृष्ण सत्य अन्वेषणे रुचिः आसीत्, क्लेशाः आसन्। अनन्तरं रामकृष्णदेवेन सह मिलितवान्, ईश्वरे यद् सर्वम् अस्ति वा, सत्यमस्ति वा, एवम् अन्वेषणम् आसीत्, प्राप्तवान्। अनन्तरं सः आगतवान्, किं तत्र न स्थितवान्, कथं जीवनीयं। गुरुः अपि तथैव उपदेशं दत्तवान्, शिष्यः अपि तथैव जीवनं कृतवान्। आत्मनो मोक्षार्थं जगद्हिताय, सम्पूर्णजगतः दुःखनिवारणार्थमेव स्वस्य जीवनम्। एक आदर्शं, जीवने आदर्शः, आधारः, तथा एक दर्शनं। ये स्वतन्त्रता संग्रामे ये सेनानिनः आसन्, सर्वस्वं राष्ट्रहिताय, राष्ट्रस्य वैभवाय समर्पणं कृत्वा जीवनं कृतवन्तः, तेषामपि जीवने तद् दर्शनमस्ति। अतः जीवने दर्शनम् अपि जीवनदर्शनम् इति वयं स्वीकर्तुं शक्नुमः। अतः तस्यापि उदाहरणानि भारते यथेष्टं सन्ति। वीरसवर्करः भवतु, महर्षि अरविन्दः भवतु, केशवबलराम हेड्गेवार् भवतु, एवं बहवः, एकः इति नास्ति, अनेके पुरुषाः महिलाः सर्वेपि सन्ति। ते समाजः एव मम मोक्षचिन्तनमपि त्यक्त्वा समाजः, समाजस्य सेवा मम जीवनलक्ष्यम्, अन्यत् सर्वं विस्मृत्य, अन्यत् सर्वमपि मुख्यं न इति विचिन्त्य जीवनं कृतवन्तः। कारणं किम्?
एतदेव दर्शनं। कारणम् अहम् एतस्य महतः प्रपञ्चस्य भागः अस्मि, तस्य सेवा करणीया, परमेश्वरस्य आराधना इति स्वीकरोतु तद्, नो चेत् धर्मस्य आराधना, धर्मस्य अनुगुणं जीवनं तद् एवमेव, तदपि समानमेव। सः भावः अग्रे आगच्छति। जीवनं दर्शनं, जीवनमेव दर्शनं। के? रामकृष्णदेवः, एषः महात्मा गान्धीजी अपि तथैव उक्तवान्, मम जीवनमेव मम सन्देशः। इत्युक्ते अहं कथं चिन्तयितवान् तथा अहं जीवनं कृतवान्। रामकृष्णदेवः सः काळीमातुः उपासनां कुर्वन् आसीत्, परन्तु तत्त्वानि श्रुतवान् अस्ति। सर्वत्र ईश्वरः एव एतदस्ति, अस्ति वा? सर्वधर्माः अपि समानाः, सर्वे मताः, सर्वाणि अपि मतानि अपि एकस्मिन्नेव मार्गे गच्छति। तेषां सर्वेषामपि लक्ष्यमेकं तत्त्वमस्ति आसीत्। तद् सः अनुभूतवान्, तथा जीवनं कृतवान्। एतेन प्रपञ्चेन सह तादात्म्यं प्राप्य तस्य जीवनम् एव दर्शनम् अभवत्, अन्यत् किमपि नास्ति। इदानीं वेदान्तस्य विषये चिन्तनीयं वा? तस्य जीवनमेव पठति चेत् पर्याप्तम्, अन्यत् किमपि पठनीयं नास्ति। सः कथं जीवितवान् तदपि किं पुरातनकथा नास्ति, आधुनिककालस्य एव जीवनम्। अतः अद्यापि एतस्य दर्शनस्य प्रायोगिकता अस्ति इति। तस्यैव शिष्यः खलु समग्रविश्वस्य कम्पनं कृतवान् विवेकानन्दः। अतः तद् जीवनं दर्शनं, जीवनेन दर्शनं, स्वस्य जीवनेन एकदर्शनस्य आविष्कारं करोति। भगवान् बुद्धः, राजकुमारः कश्चित्, लोकस्य दुःखानि दृष्ट्वा परितप्तहृदयः, तेषां दुःखानां कारणं किम् अन्वेषणं कर्तुम् आरब्धवान्। गत्वा गत्वा बोधोदयः जातः, बुद्धः अभवत्, जीवनं कृतवान्। तेन किम् अभवत्? एका महाप्रस्थानं तदभवत्, बौद्धदर्शनं तथा विकसितं। तथा जीवनेन, स्वस्य जीवनेन एकं दर्शनम् अभवत्। एवं जीवनदर्शनम् इति शब्दः तस्य विभिन्नरूपेण विश्लेषणं वयं कर्तुं शक्नुमः। एतस्य सर्वस्यापि आधारः एषः एव सनातनः विचारः, धर्मः। एषः धर्मः, तस्मिन् विषये चिन्तनं, तदर्थं जीवनं, तदर्थं सम्पूर्णजीवनस्य समर्पणम्, एतत् भारतदेशे एतस्यां भूमौ वयं द्रष्टुं शक्नुमः अद्य अपि। इति कारणेन वयम् एतत् भारतीयजीवनदर्शनम् इति वदामः। तर्हि भारतीयजीवनदर्शनं किं पाठयति? एतदेव पाठयति, स्वम् अवगच्छतु, तदर्थं प्रयत्नं करोतु, ज्ञानस्य आधारेण एव जीवनं, ज्ञानार्थमेव जीवनं, जीवनस्य लक्ष्यं ज्ञानसम्पादनं। तद् ज्ञानं किमस्ति? ज्ञानमित्युक्ते एतदेव फिसिक्स्, बयोलजि, केमिस्ट्रि, मैथमेटिक्स् केवलं न, तदपि अस्ति। तद् यथा प्रपञ्चविषये यद् ज्ञानं भवति तस्य एकः लघुभागः, तथैव महत्त्वभूतमस्ति अहं कः। तथा मम विचाराः, मम शरीरं, मम विचाराः, मम भावनाः, एतत् सर्वम् अवगत्य एतस्य सर्वस्यापि
चालकशक्तिरूपेण विद्यमानचैतन्यं किम् अस्ति तस्य अवगमनं तदा तादृशम् एकं स्थानं प्राप्नोति मनो बुद्ध्यहङ्कारचित्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे एवं प्रकारेण अहं कः चिदानन्दरूपः शिवोऽहं शिवोऽहं परन्तु तद् ज्ञानं प्राप्य अपि किं करणीयं सेवा करणीया भजनं करणीयम् आराधना करणीया कस्य ईश्वरस्य ईश्वरः कः एषः प्रपञ्चः एव अतः प्रपञ्चे विद्यमानानि सर्वाणि अपि जीवजालानि नियमस्य आधारेण चलति इति कारणेन धर्मदृष्ट्या अपि तस्याः व्यवस्थायाः किञ्चिदपि किं परिवर्तनम् अथवा व्यतिचलनं कर्तुं नास्ति मम अधिकारः तस्य अनुगुणं यत् मया कर्तुं शक्यते तद् करणीयं सा एव सेवा अतः जीवने करणीयं किमस्ति सेवा एव करणीया अतः भारतीयजीवनदर्शनं वस्तुतया वेदं वयं पश्यामः तत्रापि ऋषिः किं वदति एवं सत्यं वद धर्मं चर एतत् सर्वम् उक्त्वा वदति यानि सुचरितानि तानि त्वया सेवितव्यानि नो इतराणि मम यानि यानि कार्याणि यानि प्रवर्तनानि याः क्रियाः यानि कर्माणि सन्ति तेषु कर्मसु क्रियासु प्रवृत्तिषु सुचरितानि योग्यानि इति भवान् चिन्तयति तद् निश्चयेन अनुवर्तनं करोतु यद् अयोग्यमिति चिन्तयति तद् न करोतु तद् मम स्वार्थकारणेन मम अज्ञानकारणेन जातानि स्युः चिन्तां न करोतु तद् भवान् त्यजतु तत्र न कापि हानिः एवं स्वातन्त्र्यमस्ति सर्वेषां स्वातन्त्र्यं परन्तु तेन सह किं सर्वेषां सम्बन्धः एकात्मता एतद्द्वयमपि परमस्वातन्त्र्यं मोक्षः प्राप्तव्यः आत्मनो मोक्षार्थं तदेव प्राप्तव्यमस्ति परन्तु तद् मोक्षः इत्युक्ते कः पूर्वम् अस्माभिः चिन्तितं ज्ञानम् एतदेव ज्ञानम् अहं कः इति मम स्वभावः कः मम सामर्थ्यानि कानि मम न्यूनताः कः एवं ज्ञात्वा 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 चिन्तयित्वा अहं शुद्धचैतन्यमस्ति इति यदा ज्ञानं भवति तथा मम अन्तरङ्गं पूर्णं शुद्धं भवति तस्मिन् समये अनन्तरमपि किं करणीयं पूर्वमपि किं करणीयं पूर्वम् एतस्य ज्ञानस्य प्राप्तेः पूर्वं किं करणीयं जीवनस्य दर्शनं जीवनाय दर्शनम् इति रीत्या यद् जीवनदर्शनम् अस्माकं परम्परया ये ऋषयः अनुभविनः तेषां जीवनेन प्राप्तः अनुभवः वेदेषु इतिहासेषु पुराणेषु दर्शनेषु काव्येषु नाटकेषु सर्वत्र भिन्नभिन्नरीत्या दत्तानि सन्ति तस्य अनुसरणं तथा जीवनाय दर्शनं भवति तथा जीवनं कुर्वन्तः ज्ञानं प्राप्नुमः तथा स्वस्य जीवनम् एव दर्शनरूपेण परिवर्तयितुमपि शक्यते न्यूनातिन्यूनम् आरम्भे जीवने एक आदर्शः इति दर्शनम् एतत् स्वीकरणीयं तस्य मार्गदर्शनानि सन्ति तानि स्वीकृत्य तदनुगुणम् अध्ययनं कर्तुम् अध्यापनं कर्तुं यत् यत् कार्यम् अस्माकं हस्ते आगतमस्ति तद् कार्यं पूर्णमनसा समर्पणबुद्ध्या करणीयं तदेव अस्माकं दर्शनम् अस्मान् पाठयति अतः अहं चिन्तयामि एतत् सर्वम् एतस्मिन् देशे अद्य अपि
कथारूपेण इतिहासरूपेण सन्ति एव, परन्तु अद्यापि दृश्यन्ते, अद्यापि प्रत्यक्ष उदाहरणानि सन्ति एव, यथेष्टम्, एकं न यथेष्टं सन्ति। अतः एतस्य सनातनदर्शनस्य, जीवनदर्शनस्य, मानविकदर्शनस्य आधारभूमीति रूपेण भारतस्य स्वीकरणं, तथा वयम् एतत् भारतीयजीवनदर्शनम् इति रूपेण स्वीकुर्मः। एतावत् उक्त्वा अहं विरमामि। ये एतदर्थं व्यवस्थां कृतवन्तः ते सर्वेपि धन्यवादार्हाः, ते सर्वेपि कृतज्ञताभावनया स्मर्तव्याः, स्मर्यन्ते च। ये शृण्वन्ति तेषां सर्वेषामपि मम सादरप्रणामाञ्जलिं समर्प्य अहम् एतस्मात् विरमामि। भवतां सर्वेषां शुभाशयाः। वदामः संस्कृतं, जयतु भारतं। नमस्ते।